आत्मज्ञानजागृतिकारकम् अन्तर्नादम्। अथ अन्तर्ज्ञानजागृतिम् आरम्भयामि। अथ अन्तर्नादरूपा अन्तर्ज्ञानज्योतिप्रज्वलनारम्भम् ज्ञानगायत्रीपूजनेन करिष्यामि। ॐ आत्मप्रकाशाय नमः। ॐ आत्मज्योतिश्च विद्महे आत्मप्रभार्काय धीमहि तन्नो ज्ञानं प्रचोदयात्। ॐ आत्मज्ञानं प्रज्वलयामि। अथ आत्मज्ञानारम्भम्। कोऽहं ज्ञातुम् उत्सुकाः सर्वलोकाः परम् अलभ्यः अतिगुप्तभेदः। आत्मार्थग्रन्थाः अतिभ्रान्तिदायी परमात्मज्ञानम् अतिगुह्यवाक्यम्। ग्रन्थैः निरुक्तं जनसर्वग्राह्यं गृहीतमेतद् अनुचारितायम्। क्वचिन्निरूपणपाशकारी क्वचिन्विवेचनदुःखदायी। ग्रन्थे लिखित्वं न च सर्वसिद्धम् असिद्धवार्ता न च ब्रह्मवाक्यम्। अर्हतात्मज्ञानं सहजैव साध्यं निरतात्मज्ञानम् अतिगुह्यपाशम्। अतैव दृष्ट्वा अतिभ्रान्तलोकान् बध्नाति मायावी तमभ्रान्तिपाशात्। अतः कृतोऽयं निजज्ञानयोगं लोकान् समस्तान् रहतसत्यदातुम्। सत्यात्मज्ञानं सुलभं च सर्वं सत्यात्मज्ञानात् भवबन्धनाशम्। मत्स्थितो आत्मतत्त्वं सर्वजीवात्मने स्थितं। प्रकृतिविकृति सर्वा मयि एव विनिर्मिताः। अहं ज्ञानस्य ज्योतिर्प्रभा अहम् अज्ञानतमार्णवा। अहं पिता मेधासुतानां वेदानाम्। अहं जननी अमेधज षड्रिपूणाम्। अहं विज्ञानकारिणी मेधा अहम् अविद्याजननी क्षुधा। अहं जीवतत्त्वस्य माता अहं सर्वविश्वस्य त्राता। मयि स्थितो अन्तरात्मा शून्यात् ब्रह्माण्डनिर्मिता। अथ भ्रान्तिविवेचनम्। स्वयं च्युतोऽहं तमभ्रान्तिवर्ते अव्यक्तदायित्वविमोचनार्थे। भ्रान्त्या विनिर्मितो मोहः मोहात् लोभो विनिर्मितः। लोभात् जनितः कामः कामात् क्रोधोऽभिजायते। क्रोधात् मदोऽभिजायन्ते मदात् भवति मत्सरः। मत्सरात् जायते भ्रान्ति भ्रान्त्या च स्मृतिविभ्रमः। अस्मिन् भ्रान्तिविवर्ते यः जीवो पतति मोहितः। नष्टप्रज्ञा भवेत् तस्य चिन्तनेच्छा विनश्यति। एतत् ज्ञात्वा मयैतस्मात् तमो नाशः प्रयोजितः। आत्मज्ञानं बोधयित्वा ज्ञानज्योतिं प्रदीपिता।
ज्ञानज्योतिर्मयं भूत्वा सुखिनः सर्वजीविताः। अथ त्वं नाम विवेचनम्। ममैव प्रतिबिम्बोऽहं त्वं नाम्ना प्रकीर्तितः। सर्वमात्रास्थितं नित्यम् आत्मरूपं जीवतत्त्वं। तथा कालान्तरेणेतत् सत्यं विस्मृतो मया। पूजनीयं च सर्वं च त्वमैव अभिधीयतम्। तदोपरान्तं ज्ञानार्थे विद्यादात्री स्तुता मया। अथ विद्यादात्री पूजनारम्भम्। त्वं तमोहारी त्वं ज्ञानकारी हे वाग्वादिनी हे विद्यादात्री। प्रकृतिरूपास्त्वं विकृतिरूपास्त्वं महद्रूपास्त्वं जगद्रूपास्त्वम्। आत्मरूपास्त्वं विश्वरूपास्त्वं जीवरूपास्त्वं शिवरूपास्त्वं। पृथ्वीरूपास्त्वं आपरूपास्त्वं तेजरूपास्त्वं वायुरूपास्त्वं। शून्यरूपास्त्वं सर्वरूपास्त्वं त्रिगुणरूपास्त्वं अगुणरूपास्त्वं। बुद्धिरूपास्त्वं सिद्धिरूपास्त्वं भ्रान्तिरूपास्त्वं क्रान्तिरूपास्त्वं। नीतिरूपास्त्वं भीतिरूपास्त्वं दृष्टिरूपास्त्वं सृष्टिरूपास्त्वं। त्वमेव एतत् दिव्यं जगत्कारणमुच्यते। सर्वव्यापी सर्ववेत्ति जगन्मेधा नमोऽस्तु ते। त्वया व्याप्तं जगत्सर्वं त्वया व्याप्तं मनोऽखिलम्। प्रकृति विकृति सर्वा त्वयि एव विनिर्मिता। त्वं ज्ञानस्य ज्योतिर्प्रभा त्वम् अज्ञानतमार्णवा। त्वं माता मेधा सुतवेदानां त्वं जननी अमेधज षड्रिपूणां। त्वं विज्ञानकारिणी मेधा त्वम् अज्ञानकारिणी क्षुधा। त्वं सद्धर्मकारणा नीति त्वम् अधर्मकारणा अनीति। त्वं जागृतिदायी स्मृति त्वं भ्रान्तिदा विस्मृति। सर्वमात्रा स्थिता नित्या चराचरचितिं मता। त्वं तिष्ठसि ममात्मने त्वं तिष्ठसि जनात्मने। तमोज्ञानं दिवा रात्रौ उभयो विश्वकारकाः। आत्ममेधा मनो माता विद्यादात्री प्रसीद मे। अज्ञानतममुत्सृज्य आत्मज्ञानं प्रयच्छ मे। अथ आत्मज्ञानशोधनारम्भम्। यथा ज्ञानान्निर्मितो शान्तिनादः तथा पलायनजनितो भ्रान्तिनादः। यथा दायित्वपूर्तिजनिता ज्ञानज्योति तथा दायित्वमुक्तिजनिता तमोवर्तः। यथा दायित्वग्रहणं यच्छति आत्मसत्ता तथा दोषारोपणं यच्छति अन्यसत्ता। दायित्वमुक्तिजनितः शक्तिनाशः दायित्वपूर्तिजनिता मुक्तिप्राप्ति। मया यथा जगत्सर्वं मोहमायावृतं कृतं तथैवेताञ्जनमनान् ज्ञानज्योतिर्मयं कृतम्। अथ आत्मदर्शनम्। अहम् अविद्या अहमैव विद्या अहं सर्वज्ञाता अहं सर्वकर्ता। अहं शान्तिदाता अहं कान्तिदाता अहं भ्रान्तिकर्ता अहं क्रान्तिकर्ता। अहं नीतिध्यासः अहं भीतिध्यासः अहं ज्योतिदाता अहं प्राणकर्ता। अहं क्रोधज्वाला अहं लोभवाञ्छा अहं मोहवर्तः अहं कामतृष्णा। अहं ज्ञानज्योति अहं ध्यानशक्ति अहं धर्मत्राता अहं कर्मकर्ता। अहं दृष्टिधर्ता अहं सृष्टिकर्ता अहं विश्वबिम्बम् अहं सूक्ष्मसृष्टि। मया व्याप्तं जगत्सर्वं मया व्याप्तं मनोऽखिलं
प्रकृति विकृति सर्वा मयि एव विनिर्मिता। सर्वस्थितमिदं मम सत्यरूपं ज्ञात्वा भवित्वा बहुमोदितोऽहम्। अहं ब्रह्मरूपम् अहं शून्यरूपम् अहम् एकरूपम् अहं नैकरूपम्। अहं ज्ञानरूपम् अहं ध्यानरूपम् अहं प्राणरूपम् अहं मृत्युरूपम्। अहं प्रेमरूपम् अहं क्षेमरूपम् अहं जीवरूपम् अहम् ईशरूपम्। अहं मोहरूपम् अहं क्षोभरूपम् अहं लोभरूपम् अहं द्रोहरूपम्। अहं शान्तिरूपम् अहं तृप्तिरूपम् अहं भ्रान्तिरूपम् अहं क्रान्तिरूपम्। अहं शक्तिरूपम् अहं भक्तिरूपम् अहं भुक्तिरूपम् अहं मुक्तिरूपम्। अहं कीर्तिरूपम् अहं ख्यातिरूपम् अहं नीतिरूपम् अहं ज्ञातिरूपम्। अहं तुष्टिरूपम् अहं पुष्टिरूपम् अहं दृष्टिरूपम् अहं सृष्टिरूपम्। अहं स्थूलरूपम् अहं सूक्ष्मरूपम् अहं कालरूपम् अहं कर्मरूपम्। अहं तत्त्वरूपम् अहं सत्त्वरूपम् अहं ज्योतिरूपम् अहं द्युतिरूपम्। अहं मातृरूपम् अहं पितृरूपम् अहं भ्रातृरूपम् अहं मित्ररूपम्। अहं वृद्धिरूपम् अहं न्यून्यरूपम् ब्रह्माण्डकर्ता मम आत्मतत्त्वम्। अथ आत्मनमोकाराः। नमो आत्ममेधा नमो विश्वमेधा नमो आत्ममाया नमो विश्वमाया। नमो आत्मशक्ति नमो विश्वशक्ति नमो आत्मभक्ति नमो विश्वभक्ति। नमो आत्मभ्रान्ति नमो विश्वभ्रान्ति नमो आत्मक्रान्ति नमो विश्वक्रान्ति। नमो आत्मज्योति नमो विश्वज्योति नमो आत्मनीति नमो विश्वनीति। नमो आत्मज्ञानं नमो विश्वज्ञानं नमो आत्मध्यानं नमो विश्वध्यानं। नमो आत्मवेदा नमो विश्ववेदा नमो आत्मशान्ति नमो विश्वशान्ति। नमो रूपदाता नमो गीतदाता नमो शक्तिदाता नमो शान्तिदाता। नमो कालकर्ता नमो कालज्ञाता नमो प्राणकर्ता नमो प्राणहर्ता। नमो आत्मज्ञाता नमो विश्वज्ञाता नमो सर्वज्ञाता नमो सर्वकर्ता। नमो सर्वधर्ता नमो सर्वहर्ता नमो सर्वसाक्षी नमो अन्तरात्मा। अथ रूपदर्शनम्। प्रकृतिरूपायं महद्रूपायम् अहं रूपायं त्रिगुणरूपायं। सत्त्वरूपायं महत्त्वरूपायं रजोरूपायं तमस्वरूपायं। शून्यरूपायं भूतरूपायं पृथ्वीरूपायं आपरूपायं। तेजरूपायं मेघरूपायं वातरूपायं नादरूपायं। मनोरूपायं तनोरूपायं बुद्धिरूपायं सिद्धिरूपायं। कामरूपायं क्रोधरूपायं लोभरूपायं मोहरूपायं। कार्यरूपायं कर्मरूपायं दण्डरूपायं प्राप्तिरूपायं। बन्धरूपायं गन्धरूपायं वेदरूपायं भेदरूपायं। श्लाघ्यरूपायं भाग्यरूपायं भव्यरूपायं दिव्यरूपायं। क्षेमरूपायं प्रेमरूपायं कष्टरूपायं द्रोहरूपायं। ध्यानरूपायं दानरूपायं गानरूपायं प्राणरूपायं। बालरूपायं वृद्धरूपायं
मित्ररूपायं शत्रुरूपायं सृष्टिरूपायं नाशरूपायं स्थूलरूपायं सूक्ष्मरूपायं जीवरूपायं ईशरूपायं ज्ञेयरूपायं ज्ञानरूपायं मत्स्थितोऽहं त्वत्स्थितोऽहं सर्वस्थितोऽहं परमात्मतत्त्वम्। अथ सर्वोन्नतिं प्रार्थयामि। अहं च त्वं च सर्वं च प्रज्ञावन्तं भवन्तु नः। अहं च त्वं च सर्वं च संज्ञावन्तं भवन्तु नः। अहं च त्वं च सर्वं च शक्तिवन्तं भवन्तु नः। अहं च त्वं च सर्वं च भक्तिवन्तं भवन्तु नः। अहं च त्वं च सर्वं च प्रीतिवन्तं भवन्तु नः। अहं च त्वं च सर्वं च नीतिवन्तं भवन्तु नः। अहं च त्वं च सर्वं च शुद्धिरूपं भवन्तु नः। अहं च त्वं च सर्वं च सिद्धिवन्तं भवन्तु नः। अहं च त्वं च सर्वं च लक्ष्मीवन्तं भवन्तु नः। अहं च त्वं च सर्वं च औक्षवन्तं भवन्तु नः। अथ फलश्रुति। ज्योतिर्मयमिदमन्तर्नादं सायं प्रातः पठेन्नरः मेधावान् भवित्वा सः लोकप्रियं भविष्यति। शुद्धकाये चिन्तयित्वा त्रिसन्ध्यं यः पठेन्नरः शान्तिरूपं भवित्वा सः कीर्तिवन्तं भविष्यति। षण्मासे यो पठेन्नित्यम् आत्मज्ञाता भविष्यति। वर्षत्रयं ध्यायति यो सर्वज्ञाता भविष्यति। स्वहस्ते लिखित्वा यः शतलोकान् ददात्यदं पूजनीयं भवित्वा सः साक्षात्कारी भविष्यति। स्वेच्छया पाठयेदेनं जीवन्मुक्तो भविष्यति। अनुवादयति अन्यभाषाम् ईशरूपं भविष्यति। इति ज्ञानज्योतिदर्शनमार्गारम्भं स्वीकृतः। अथ ज्ञानमार्गक्रमणम् आरम्भयामि। अहं ज्ञानरूपम् अहं शक्तिरूपं जगन्निर्मितायं ममैवात्मतत्त्वं परमेशरूपं मम प्राणज्योति भाग्यस्य अस्मान् अहमैव कर्ता। एतत् ज्ञात्वा मुदितो मुक्तपाशात् दायित्वदैवस्य मम धारयामि। सविवेकं रचयामि भाग्यं भवामि संवेदनप्रेमरूपम्। आत्मज्ञानं बहुशक्तिदायी आत्मज्ञानं भवमुक्तिदायी। प्राप्तुमेतद् आत्मज्ञानम् अन्तर्नादात् सहजसाध्यम्। ददामि इष्टम् अतिलभ्य ज्ञानं करोमि बन्धं सहजैव नष्टम्। पाशमुक्तान् सर्वलोकान् कृत्वा लब्धं परं सुखम्। कर्मबन्धात् मुक्तभूत्वा जीवनं योजयाम्यहम्। उद्दिश्य मम जन्मस्य ज्ञात्वा तत्पूरयाम्यहम्। आत्मप्रकाशाय नमः। आत्मज्योतिश्च
विद्महे आत्मप्रभार्काय धीमहि तन्नो ज्ञानं प्रचोदयात्। ॐ आत्मज्ञानं प्रज्वलयामि। अहं सोऽहम्। अहं सोऽहम्। अहं सोऽहम्।